धारावाहिकं गीताप्रश्नोत्तरं प्रथमोऽध्यायः। लेखकः श्रीनारदोपाध्यायः। यदा कौरवपाण्डवोर्मध्ये भूमिविषयकं दायभागं निमित्तीकृत्य युद्धं निश्चितं जातं तदा उभयपक्षीयाः धर्मस्थाने कुरुक्षेत्रे सशस्त्रं सरोषं च सम्मिलिताः अभवन्। जन्मान्धः धृतराष्ट्रः युद्धभूमौ कस्मिन् समये किं प्रवृत्तं स्यात् इति युद्धवार्तां दिव्यदृष्टिं प्राप्तवतः सञ्जयात् श्रुतवान् आसीत्। कौरवपक्षीयाः दुष्टमतयः आततायिनः च आसन्, परन्तु पाण्डवाः धर्मपरायणाः महात्मानाः च। तद्युद्धं धर्मोधर्मयोः मध्ये प्रवृत्तं युद्धम् इति वक्तुं शक्यते। धृतराष्ट्रः सद्यः युद्धावार्ता का इति व्याकुलतया सञ्जयं पृच्छति। सञ्जयः च व्यासदेवेन प्रदत्तया दृष्ट्या तद् युद्धदृश्यं पश्यन् तस्मै उत्तरं ददाति। इत्ययम् एव क्रमः प्रावर्तत तयोर्मध्ये। धृतराष्ट्र उवाच। सञ्जय, ते युयुत्सवः मत्पुत्राः पाण्डुपुत्राः च कुरुक्षेत्रे समवेताः सन्तः इदानीं किं कुर्वन्तः सन्ति? कथय। सञ्जय उवाच। महाराज, अस्मिन् समये भवत्पुत्रः दुर्योधनः व्यूहाकारे स्थितां पाण्डवसेनां सम्यक् वीक्ष्य द्रोणाचार्यगुरोः समीपं गतवान्। उक्तवान् च, आचार्य, तव बुद्धिमता शिष्येण धृष्टद्युम्नेन व्यूहरचनया संस्थितं महत् सैन्यबलं पश्य इति। आचार्य उवाच। कान् पश्यानि दुर्योधन? दुर्योधन उवाच। पाण्डुपुत्राणाम् अस्यां सेनायां महतः शूरवीरान् पश्य। येषां हस्ते महान् धनूंषि विराजन्ते। एते सर्वे भीमसमानाः बलवन्तः सन्ति। युयुधानः, राजा विराट्, महारथी द्रुपदः, दृष्टकेतुः, चेकितानः, पराक्रमी काशीराजः चेति एते युद्धकलायाम् अर्जुनसमानाः सन्ति। अन्यच्च पुरुजित्, कुन्तिभोजः च एतौ द्वौ भ्रातरौ अपि स्तः। एवमेव नरेषु श्रेष्ठः शैभ्यः, पराक्रमी युधामन्युः, बलवान् उत्तमौजाः चेते सन्ति। तथैव सुभद्रापुत्रः अभिमन्युः, द्रौपदेयाः पञ्चपुत्राश्च विराजन्ते। एते सर्वे हि महारथाः एव सन्ति। आम्, ते पाण्डवपक्षीयाः शूरवीराः तु मया दृष्टाः, परन्तु अस्माकं सेनायां चेत् के सन्ति? आचार्यवर्य, अस्माकं सेनायामपि विशेषाः पुरुषाः सन्ति। स्वयं त्वं गुरुदेवः असि। एवं पितामहः भीष्मः, कर्णः, युद्धवीरः, कृपाचार्यः, अश्वत्थामा, विकर्णः, भूरिश्रवाः चेते सन्ति। तथैव अन्येऽपि बहवः शूरवीराः अस्माकं पक्षे सन्ति। ते सर्वेऽपि मदर्थे जीवनसमर्पिताः, युद्धार्थं सन्नद्धाः, युद्धकलायां च निपुणाः सन्ति। उभयोः सेनयोः शूरवीरान् गुरुवे प्रदर्श्य ततः दुर्योधनः किं कृतवान् सञ्जय? दुर्योधनः मनसि एव अचिन्तयत् यत् पाण्डवसेनायाः अपेक्षया अस्मत्सेना किञ्चित् दुर्बला इव भाति। यतोहि उभयपक्षपातिना भीष्मेण अभिरक्षिता अस्माकं सेना पाण्डवसेनां विजेतुम् अपर्याप्ता, असमर्था चैवास्ति। परन्तु भीमेन अभिरक्षिता सा पाण्डवसेना अस्माकं सेनां विजेतुं पर्याप्ता, समर्था च दृश्यते इति।
एवं विचारणायाः अनन्तरं दुर्योधनेन किं कृतं सञ्जय? राजन्, भीष्मः द्रोणश्च एतौ उभयपक्षपातिनौ स्तः इति दुर्योधनः पूर्वमेव जानाति स्म। अतः सः तौ प्रसादीकर्तुं वञ्चनया युद्धे प्रेरयितुं च स्वकीयान् शूरवीरान् उद्दिश्य एवम् उद्घोषयन् अस्ति। भवन्तः सर्वेषु अयनेषु दृढतया स्थिताः सन्तः पितामहं भीष्मं सर्वतोभावेन रक्षन्तु इति। तदनन्तरं तत्र किं जातं सञ्जय? निजरक्षावार्तां श्रुत्वा पितामहः भीष्मः दुर्योधनस्य प्रह्लादनार्थं सहसा सिंहवत् गर्जनं कृत्वा स्वशङ्खम् उच्चैः निनादितवान्। भीष्मस्य शङ्खनादस्य अनन्तरं किम् अभूत्? पितामहः भीष्मस्तु दुर्योधनस्य प्रसादनार्थमेव शङ्खं निनादितवान् आसीत्, परन्तु कौरवसैनिकाः तु तद्युद्धारम्भस्य घोषणां हि अमन्यन्त। अतः भीष्मस्य शङ्खध्वनिं श्रुत्वा सर्वैः स्वकीयाः शङ्खाः, धैर्यः, पणवाः, मृदङ्गाः च इत्येतानि वाद्यानि निनादितानि अभवन्। तेन निनादकार्येण सह मिश्रितध्वनिः तुमुलः भयङ्करश्च सञ्जातोऽस्ति। यदा कौरवपक्षीयैः वाद्यानि निनादितानि तदा किम् अभूत् सञ्जय? यद्यपि एकपक्षीयस्य वाद्येषु निनादितेषु अपरपक्षीयस्य अपि वाद्यानि नादनोचितानि एव आसन्, तथापि तस्यै पाण्डवसेनायै न केनापि आज्ञा दत्ता। एवं चेदपि श्वेतैः हयैः युक्ते महती रथे स्थितवन्तौ भगवान् श्रीकृष्णः पाञ्चजन्यनामकं शङ्खम् एवञ्च अर्जुनः देवदत्तनामकं शङ्खम् उच्चैः निनादितवन्तौ। तदनन्तरं भीमः पौण्ड्रनामकं, युधिष्ठिरः अनन्तविजयनामकं, नकुलः सुघोषनामकं, सहदेवः मणिपुष्पकनामकं च स्वीयं स्वीयं शङ्खं ते निनादितवन्तः। सञ्जय, तत्रत्याः अन्ये अपि शङ्खादिवाद्यानि निनादितवन्तः किम्? आम् राजन्, पाण्डवपक्षीयः महाधनुष्मान् काशीराजः, अजेयः सात्यकिः, राजा द्रुपदः, द्रौपदेयाः पञ्चपुत्राः, महाबाहुः सुभद्रापुत्रः अभिमन्युश्च इत्येते अपि स्वशङ्खान् उच्चैः दध्मुः। पाण्डवपक्षीयाणां तस्य शङ्खध्वनेः परिणामः कः जातः? पाण्डवसेनया निनादितः सः शङ्खध्वनिः अत्यन्तं भयङ्करः आसीत्। आकाशे पृथिव्याञ्च सर्वत्र सः व्यापकः अभवत्। सः ध्वनिः अन्यायपूर्वकं राज्यम् अपहर्तुम् उद्यतानां कौरवाणां हृदयानि व्यदारयत्। शङ्खादिवाद्यानां निनादनानन्तरं पाण्डवैः किं कृतं सञ्जय? उच्यताम्। हे राजन्, शङ्खादीनां निनादनानन्तरं युद्धारम्भावसरे च भवत्सम्बन्धिनः तान् कौरवान् वीक्ष्य कपिध्वजः अर्जुनः अनुरुद्यम्य ऋषिकेशं श्रीकृष्णम् एतद्वचनम् उक्तवान्। किं वचनं तत्? शीघ्रं वद। अर्जुन उवाच, हे अच्युत, उभयोः सेनयोः मध्ये मम रथं स्थापय। श्रीकृष्ण उवाच, किमर्थं स्थापयाम् अहम्? अर्जुन, कथम् एतत् उभयोः सेनयोर्मध्ये? मया कैः सह योद्धव्यम् इति अस्मिन् सङ्ग्रामोद्यमे स्थितान् योद्धुकामान् शूरवीरान् सम्यक् पश्येयमहम्। अस्मिन् रणे दुर्योधनस्य प्रियङ्करान् तान् समवेतान् राज्ञः अपि पश्येयम्। एवम् अर्जुने उक्ते
भगवता श्रीकृष्णेन किं कृतं सञ्जय? राजन्, जितनिद्रेण अर्जुनेन एवमुक्ते सति अन्तर्यामी भगवान् श्रीकृष्णः पितामह भीष्मस्य द्रोणाचार्यस्य सर्वेषां राज्ञाञ्च सम्मुखे उभयोः सेनयोर्मध्ये च स्वरथं स्थापयित्वा अर्जुनम् अब्रवीत्। कृष्णः किम् अब्रवीत्? झटिति वद। अर्जुन, एतान् समवेतान् कुरुवंशिनः पश्य। एवं भगवती उक्तवती सति किम् अभूत् सञ्जय? तत्पश्चात् तत्र उभयोः सेनयोर्मध्ये स्थितान् पितृतुल्यान् पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् मित्राणि श्वशुरान् सुहृदः एवम् अन्यान् अपि सम्बन्धिनः दृष्ट्वा अर्जुनः परमकरुणया व्याकुलः विषादग्रस्तः च जातः। ततः भगवन्तम् उक्तवान्, सः किम् उक्तवान् वद सञ्जय। हे कृष्ण, एतान् युद्धार्थं स्थितान् स्वकीयान् सम्बन्धिनः सम्मुखे अवलोक्य मम सर्वाणि गात्राणि सीदन्ति, मुखं च शुष्यति, मम शरीरे कम्पनं रोमहर्षस्य जायते, हस्तात् गाण्डीवधनुः संसृते, मम त्वक् परिदह्यते, मम मनः अपि भ्रमदस्ति, अहमत्र स्थातुमपि असमर्थः एव। अर्जुन, त्वयि शूरवीरे सत्यपि सहसा एतादृशी दुस्थितिः कुतः समागता? अत्र स्थातुमपि असमर्थः असि त्वं, किमर्थं वा? एतत् अतिरिक्तं त्वयि अन्यत् किं जातम्? उच्यताम्। हे केशव, शकुनानि अपि विपरीतानि एव पश्यामि। रणभूमौ कुटुम्बिनः हत्वा कः लाभः स्यात्? एतान् दुष्टान् हत्वा राज्यमपि त्वं कथं प्राप्स्यसि? हे कृष्ण, राज्यं विजयं सुखं च न किमपि इच्छाम्यहम्। राज्येन भोगैर्वा जीवितेन किम्? अर्जुन, विजयादिकं त्वं किमर्थं नेच्छसि? किं कारणं तत्र? गोविन्द, वयं पाण्डुपुत्राः यदर्थे राज्यं सुखानि भोगान् च प्राप्तुम् इच्छामः, तदर्थे हि एते सर्वे कुटुम्बिनः प्राणेच्छां धनेच्छां च परित्यज्य युद्धे मरणार्थं समुद्यताः दृश्यन्ते। के सन्ति ते? एते हि आचार्याः, पितरः, पुत्राः, पितामहाः, मातुलाः, श्वशुराः, पौत्राः, शालाः तथा च अन्येऽपि बहवः सम्बन्धिनः च विराजन्ते अत्र। यदा ते हि त्वां हन्तुम् उद्यताः तदा त्वं किं करिष्यसि? एते माम् अवश्यं हन्युः, परन्तु हे गोविन्द, किं पुनः पृथिव्याः राज्यार्थमेव अपि तु त्रैलोक्यराज्यार्थमपि एतान् हन्तुं नेच्छामि अहं कदाचिदपि। धनञ्जय, राज्ये प्राप्ते सति तु महत् सुखप्रसन्नतादिकं भवति, तर्हि किं त्वं राज्यसुखमपि न वाञ्छसि? न हि जनार्दन, एतान् स्वकीयान् सम्बन्धिनः धार्तराष्ट्रान् हत्वा अस्माकं का प्रसन्नता भवेत्? एतान् आततायिनः हत्वा तु अस्मासु पापमेव आश्रयेत्। अतः एतान् स्वजनान् हन्तुं वयं न इच्छामः, यतोहि एतेषां हननेन वयं न कदापि सुखिनः भवेम। त्वं पृष्ठतः उपसरसि नु, परन्तु एते त्वां हन्तुम् एव उद्यताः सन्ति। एतत् कथं स्वीकर्तुं शक्यते त्वया? हे माधव, यद्यपि एते विवेकरहिताः दुर्योधनादयः कुलनाशदोषान् मित्रद्रोहापराधं च न पश्यन्ति, तथापि वयं तद्दोषान्
जानन्तः अपि अस्मात् पापकार्यात् कथं वा न अपसरामः? अर्जुन, त्वया उक्तं यत् कुलनाशदोषान् पश्यन्तः वयम् अस्मात् अननपापात् कथं न विरमामः इति। परन्तु यदि कुलनाशः अपि स्यात् तदा का हानिः? हे कृष्ण, यदि कुलधर्मः नश्यति तर्हि तत् कुलम् अधर्मः तिरस्करोति। कुलधर्मे नष्टे सति अन्यत् किं स्यात् अर्जुन? अधर्माभिभवात् कुलस्त्रियः दूषिताः भवन्ति। ताः दूषिताः भवेयुः नाम तेन किं स्यात्? हे माधव, स्त्रीषु दुष्टासु वर्णसङ्करः उत्पद्यते खलु? वर्णसङ्करः जायते, ततश्च किं भवेत्? कृष्ण, सः वर्णसङ्करः कुलघातिनां सम्पूर्णकुलं नरकं प्रति नयति। श्राद्धतर्पणादिकम् अप्राप्य पितरः अपि स्वस्थानात् पतन्ति। एतैः वर्णसङ्करोत्पन्नैः दोषैः कुलघातिनां परम्परया आगताः कुलधर्माः जातिधर्माः च सर्वे विनश्यन्ति। तर्हि तेषां का गतिः भवेत्? येषां च कुलधर्माः नष्टाः स्युः। हे अच्युत, अस्माभिः एतत् परम्परया श्रुतमस्ति यत् तादृशाः लुप्तधर्माः बहुकालपर्यन्तं नरकवासिनः भवेयुः। तर्हि युद्धपरिणामं पूर्वमेव जानन्तः यूयं कथं वा इदानीं युद्धार्थं सन्नद्धाः स्त अत्र? अयमेव आश्चर्यकरः दुःखप्रदस्य विषयः यत् वयम् इदानीं महत्पापं कर्तुम् उद्यताः स्मः। राज्यसुखकामिनः वयं लोभवशीभूताः सन्तः स्वकीयान् एव कुटुम्बिनः हन्तुं सन्नद्धाः स्मः। अहो, एवं चेत् सम्प्रति त्वं किं कर्तुमनाः? राज्यसुखकामिनः वयं लोभवशीभूताः सन्तः स्वकीयान् एव कुटुम्बिनः हन्तुं सन्नद्धाः स्मः। अहो, अस्माद्युद्धात् विरंस्यामि। यदि मयि एवं सत्यपि ते शस्त्रहस्ताः धातराष्ट्राः मां हन्युः तदा तु तन्मे मरणं क्षेमतरं हि भवेत्। एतदुक्त्वा अर्जुनेन किं कृतं सञ्जय? हे राजन्, तदुक्त्वा शोकेन व्याकुलः अर्जुनः सबाणं धनुः त्यक्तवान्। ततश्च रथस्य मध्यभागे शिरम् अवनमय्य उपाविशत् इति। इति श्रीमद्भगवद्गीतायाः प्रश्नोत्तरसम्बद्धः प्रथमोऽध्यायः सम्पूर्णः। शुभं भूयात्।